व्याख्या मुद्रां करसरिजैः पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य भ्री भी ह्री भ्री हु मद जन धन दरिद्रा जागरां प्रत्ययात् पूर्वं पिति अचः कर्तृयकि थलि च सेटि डन्तो वा संज्ञायामुपमानम् एतेषां सूत्राणां व्याख्यानं जायमानं विद्यते। यथा भवन्तः जानन्ति पूर्वं तस्य सूत्रस्य यद् व्याख्यानं काशिकायां वर्तते तत्र विचारः भवति, अनन्तरं भाष्यग्रन्थे विचारः जायते। अत्र सूत्रमिदं किं करोति एतद्विषये एतस्य सूत्रस्य अर्थम् अतीव सरलरीत्या प्रस्तौति काशिकाकारः। सः कथयति भी धातुः ह्री धातुः अर्थात भी भये ह्री लज्जायां भ्री भरणे हु दानाधनयोः मद धातुः जन धातुः धन धातुः दरिद्रा धातुः जागृ धातुः। तो एतेषाम् अभ्यस्तानां तत्र लसारधातुके पिति प्रत्यये परे प्रत्ययात् पूर्वम् उदात्तं भवति। प्रत्ययात् यत् पूर्वं तत् उदात्तं भवति। यथा अत्र बिभेति इति उदाहरण बिभेति जिह्रेति बिभर्ति जुहोति इति एतानि उदाहरणानि पूर्वं दत्तानि सन्ति। अत्र भी धातुः यदात्र लट्लकारे तिप्रत्ययः भवति भीतीत्यवस्थायां जुहोत्यादिभ्यः उष्णु इति सूत्रेण अत्र श्लु प्रत्ययः क्षमतां तत्र कर्तरिशब्देन शप् प्रत्ययः भवति। अनन्तरं शपः जुहोत्यादि उष्णु इति सूत्रेण श्लुपदेन तस्य शपः लोपः भवति। तदा श्लौच इस सूत्रेण अत्र द्वितीयाधिकारी सति बिभीति गुणे च कृते बिभेति भवति। अत्र अभ्यस्तः भवति बिभे इति। तो प्रत्ययात् पूर्वं लसार्धातुकम् अत्र भवति ति इति। पित् लसार्धातुकं ति इति वर्तते। तिप् यतोहि पित् वर्तते। तो तस्मिन् परे प्रत्ययः अपि ति इति वर्तते। तस्मात् पूर्वं किं वर्तते? तस्मात् पूर्वं वर्तते अभ्यस्तः। अभ्यस्तस्य यः अन्त्यः स एव प्रत्ययात् पूर्वः वर्तते। विभे इत्यत्र भे घटकः एकारः सः उदात्तः भवति। एवं जिह्रेति इति ह्रे इति उदात्तः भवति। बिभार्ति इति भो घटकः अकारः उदात्तः भवति। जुहोति इत्यत्र हो घटकः ओकारः उदात्तः भवति। एवमेव मद धातुः ममत्वरः परिज्मा एवं अत्र वर्तते। ममत्व यद्यपि मद धातुः अत्र वर्तते स च मद धातुः जुहोत्यादिगणे नास्ति। तथापि अत्र वेदे बाहुल्यकात् अत्र
श्लू भवति तेन अत्र मद धातोः लोट लकारे प्रथम पुरुषे एकवचने मद ति इत्यवस्थायाम् अत्र बाहुल्यकात् शपः श्लू कृते द्वित्वाधिकारे सति ममद तो ति इति भवति। दकारस्य चर्त्वे ममत्ति इति भवति। एरु इति उत्ते सति ममत्तु इति। अत्र ममत्तु इत्यत्र ममद इति अभ्यासः प्रत्ययात् पूर्वम् अत्र म घटकः अकारः सः उदात्तः भवति। ममत्तु नः परिचिमा मदे बहुलं छन्दसि विकरणात् श्लू प्रत्ययः एवं जननदिन्द्रम् अत्र जननत इति रूपं वर्तते। अत्र लेट लकारे जननत इति रूपं भवति। कथं भवति जननत इति रूपं तावत् पूर्वं विचार्यते। तत्र जनधातोः लेट लकारः अत्र प्रथम पुरुषैकवचने तिप् इति प्रत्ययः भवति। तेन जनति इति जायते। जनति इत्यवस्थायाम् अत्र किं भवति? अत्रापि तत्र जनति इत्यवस्थायाम् अत्र शप भवति। शप किम्? अत्र यद्यपि अत्र जनधातुः अत्र दिवादिगणे पठितः वर्तते। तेन अत्र दिवादिभ्यः शन इति शन प्रत्ययस्य प्राप्तिर्भवति। किन्तु अत्र शपं विधाय बाहुल्यकात् तस्य उष्णु कृते सति अत्र जनति इति भवति। द्वित्वाधिकरे जजनति इति भवति। अत्र लेटो डाटो इति सूत्रेण अडागमः भवति। तेन जजन अति इति जायते। जननति इति भवति। तिघटकैसिकारस्य इतस्य लोपः परस्मैपदेषु इति सूत्रेण इकारस्य लोपे कृते सति जननत इति रूपं जायते। जननत इत्यत्रापि द्वित्वं वर्तते। तेन अभ्यस्संज्ञा अपि जायते। फलतः अत्र जननत इत्यत्र प्रत्ययात् पूर्वः भवति न घटकः अकारः सः उदात्तः भवति। एवं धन धान्य इति धातु धन धान्य इति धातोः अपि अत्र लेट लकारे शपि श्लू कृते बाहुल्यकात् अथ च अत्र द्वित्वादिकारे सति लेटो डाट् इत्यनेन अडागमे इतस्य लोपः परस्मैपदेषु इत्यनेन तिघटकस्य इकारस्य लोपे दधनत् इति रूपं भवति। अत्रापि तथैव अत्र प्रत्ययात् पूर्वम् उदात्तं भवति। एवं दरिद्रा दुर्गतौ इति धातु एवं जागृ निद्राक्षय इति धातु एतौ द्वावपि धातु अदादिगणे वर्तेते। अतः अत्र शपः लुक् भवति। तेन दरिद्राति जागर्ति इति रूपं सिद्ध्यति। अत्र प्रत्ययात् पूर्वं दरिद्रघट इत्यत्र दरिद्राति इत्यत्र द्विघटकः इकारः वर्तते। एवं जागर्ति इत्यत्रापि अत्र ग घटकः रेफः भवति। गुणे कृते अत्र अर इति कृते तत्र ग घटकः अकारः जायते। तो एवं रीत्या अत्रापि प्रत्ययात् पूर्वस्य उदात्तता अत्र जायते। अत्र प्रश्नः भवति एतेषां भी प्रभृतीनां परिगणनं किमर्थं कृतं वर्तते? तद्विषये काशिकाकारः वदति यत्र येषां गणना नास्ति तत्र न भवति। एवं यत्र पित नास्ति तत्रापि एतस्य सूत्रस्य प्रवृत्तिर्नैव जाते।
यथा दरिद्रति दरिद्रति अत्र झी प्रत्यय झी इत्यस्य स्थाने झ इत्यस्थाने अत्र अत आदेशः भवति अत आदेशे कृते अत्र अति इति जायते अत्र द्राघटकस्य आकारस्य लोपे सति दरिद्रति इति रूपं सम्पद्यते तो अत्र तिप् प्रत्ययः अति प्रत्यय अर्थात अन्ति इति झी इति प्रत्यय तिप् नास्ति पित् नास्ति अतः अत्रापि एतस्य प्रवृत्तिर्न जायते फलतः अत्र प्रत्ययस्वरेण अन्तोदात्तता जायते एवं ददाति इत्यत्र धातुस्वरेण तत्र मध्योदात्तता भवति यत् धातोः सूत्रम् अन्तोदात्तं करोति तो एवं रीत्या एतस्य व्याख्यानं सूत्रस्य काशिका ग्रन्थे वर्तते। अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्ये एतस्य सूत्रे कीदृशः विचारः वर्तते। भाष्यकारः अत्र वदति ध्यादिग्रहणं किमर्थं पूर्वम् अयमेव प्रश्नः तत्र वर्तते। यद्यपि इतः पूर्वं सूत्रविषये चिन्तयन् प्रदीपकारः कैयटः कथयति वस्तुतः एतेषु स्थलेषु अनुदात्ते च इति सूत्रेण आद्युदात्तस्य प्राप्तिरासीत् तं प्रबाद्य प्रत्ययात् पूर्वम् उदात्त विधानार्थम् इदं सूत्रम् आरब्धं वर्तते इति अत्र एतस्य सूत्रस्य प्रयोजनम् अत्र प्रदर्शितवान् कैयटः। एकः अपरूपी निर्देशः उद्योतकारस्य वर्तते यतो हि भी ह्री भ्री हु मद जन धन दरिद्रा जागराम अत्र जागराम इति कथं रूपं स्यात् सूत्रे एव चेत् तत्र जागृ इति शब्दः तत्र शब्दरूपेण स्वीक्रियते तर्हि ऋकारान्तत्वात् यथा धातॄणाम् इति रूपं भवति तथैव अत्र जागृणाम् इति रूपं स्यात्। भ्रीहि भी ह्री भ्री हु मद जन धन दरिद्रा जागृणाम् प्रत्ययात् पूर्वं पीति एवं रूपेण भाव्यं सूत्रम् किन्तु दरिद्रा जागराम इति रूपेण अत्र सूत्रं प्रदर्शितं वर्तते तत् कथम्। अथवा इकस्तिपो धातु निर्देशे अत्र जागृति इति जागर्ति इति रूपं स्यात् जागर्ति नाम इति वा भवेत् तत् कथम् अत्र जागराम इति प्रयोगः अत्र कृतः वर्तते सूत्रे तद्विषये अत्र नागेशः कथयति जागराम इति सौत्रः निर्देशः अत्र सौत्रः निर्देशः वर्तते। अथवा अत्र गुणं विधाय जागृ इत्यत्र गुणं प्रधाय जागृ आम अत्र गुणः भवति तेन गुणे कृते गृ इत्यस्य ऋकारस्य अर इति गुणे कृते जागराम इति वा भवेत् एवं रूपेण अत्र चिन्तितं। वस्तुतः अत्र जागृ आम इत्यवस्थायाम् अत्र सौत्रात् गुणे कृते जागराम इति अत्र सिद्ध्यति एवं रूपेण एतादृशः विचारः अत्र प्रदर्शितः। भाष्यकारस्तु केवलं भ्यादिग्रहण विषये एव अत्र चिन्तयति। भाष्यकारः सः कथयति भ्यादिग्रहणं किमर्थम् उच्यते येषां गणे पाठः नास्ति तत्रापि प्रत्ययात् पूर्वः उदात्तः न भवेत् इति कृत्वा अत्र भ्यादीनां ग्रहणं वर्तते। तेन ददाति दधाति दा दुदाय दाने दुधाय पोषणे एतेषां धातूनाम् अत्र पाठः नास्ति अत्र गणना नास्ति इति कृत्वा एतेषु स्थलेषु अभ्यस्तस्य तत्र यः
तत्र प्रत्ययात् पूर्वः यः वर्तते तस्य उदात्तता न भवति। यद्यपि अभ्यस्तानामादि इति सूत्रेण आदेः उदात्तता प्राप्ता आसीत् तं प्रबाध्य अनेन सूत्रेण प्रत्ययात् पूर्वः उदात्तः भवति, किन्तु अत्र अनयोः धात्वोः पाठः नास्ति इति कृत्वा अत्र आदिरेव उदात्तः भवति। यत् अत्रैव उक्तम् अत्र अनुदात्ते च इत्यनेन आदिउदात्तत्वं विधीयते एतेषु स्थलेषु। येषां पाठः तेषां तत्र प्रत्ययात् पूर्वः उदात्तः भवति इति तात्पर्यं ज्ञातव्यं वर्तते। अग्रे तत्र कश्चन एकदेशी एतद्विषये कथयति, नैतदस्ति प्रयोजनम् अभ्यस्तस्वरः अत्र बाधकः भविष्यति, अभ्यस्तस्वरः अत्र बाधकः भविष्यति, अतः अत्र प्रत्ययात् पूर्वः उदात्तः न भवितुमर्हेत्, पाठाभावेऽपि न कश्चन दोषः। तदा उच्यते अन्ततः उभयं स्यात्। अन्ततः उभयं स्यात्। अन्ततः इत्युक्ते विरोधासमावेशाभावे पर्यायेण उभयोः प्रवृत्तिः स्यात् इत्यर्थः। कदाचित् आद्युदात्तः स्यात्, कदाचित् अन्तोदात्तः स्यात्। अभ्यस्तस्वरोत्र बाधकः भविष्यति, अन्ततः उभयं स्यात्। अनवकाशाः खल्वपि विधयः बाधकाः भवन्ति। अनवकाशाः खल्वपि विधयः बाधकाः भवन्ति। सावकाशस्य अभ्यस्तस्वरः। तत्र प्रश्नः भवति, के विधयः बाधकाः भवन्ति? अनवकाशाः। ये विधयः प्राप्तावकाशाः न सन्ति ते अववादत्वात् बाधकाः भवन्ति। अयं च विधिः सावकाशः। सावकाशश्च अभ्यस्तस्वरः। प्रश्नः भवति, कः अवकाशः? कः अवकाशः उच्यते? मिमीते इत्यत्र। मिमेते इत्यत्र अत्र अनुदात्ते च इति सूत्रेण आद्युदात्तता अत्र सिद्धा भवति अभ्यस्तस्वरस्य। फलतः अभ्यस्तस्य सावकाशत्वात् अभ्यस्तस्वरः एव परत्वात् अनेन बाध्यते। अतः प्रत्ययात् पूर्वः उदात्तः स्यात्, आद्युदात्तः न स्यात् चेद्भ्यादीनां पाठः न भवेत् इति कृत्वा तदर्थम् एतस्य पाठः अत्र स्वीक्रियते। अग्रे तावत् पुनः विचारः प्रवर्तते, भवतु नाम किन्तु प्रत्ययात् पूर्वम् उदात्तम् इत्युक्तं वर्तते, तत्कथम्? अथ प्रत्ययग्रहणं किमर्थं वर्तते? प्रत्ययात् पूर्वम् उदात्तं भवति इति कथनस्य कः आशयः? प्रत्ययात् पूर्वस्य उदात्तत्वं यथा स्यात् आटः पूर्वस्य मा भूत्। प्रत्ययात् पूर्वम् उदात्तः स्यात्, आटः पूर्वस्य न भवेत्। कुत्र आटः पूर्वस्य भवति? यथा बिभयानि इत्यत्र वर्तते। अत्र भीभय इति धातुः वर्तते। अत्र लोट लकारः शप् प्रत्ययः भवेत्, इत्यादिकार्यं भवति। बिभि मि इति जायते। मेर्निः इत्यत्र नीत्यादेशः आडुत्तमस्य पिच इति सूत्रेण अत्र आडागमः भवति। बिभि आ नि इति जायते। भी घटक इकारस्य गुणे अयादेशे बिभयानि इति रूपं सिद्ध्यति। अत्र प्रत्ययात् पूर्वम् इत्युदात्ते सति अत्र बिभयानि इत्यत्र आटः उदात्तता जायते। तेन बिभयानि इत्यत्र या घटकः आकारः उदात्तः भवति चेत् प्रत्यय इत्यस्य ग्रहणं न स्यात्। तर्हि यतोहि आडागमः तत्र आनिः इत्येव वर्तते, नेः इत्येव वर्तते इति कृत्वा सुप्रत्ययस्य अत्र अङ्गं भवति इति कृत्वा आटः पूर्वस्य अत्र स्यात्। तेन बिभया इत्यत्र भ घटकः आकारः उदात्तः स्यात् चेत् प्रत्ययात् पूर्वम् इति कथनं न भवेत्। अतएव तत्र भाष्यकारः कथयति प्रत्ययात् पूर्वस्य उदात्तत्वं यथा स्यात् आटः पूर्वस्य मा भूत् इति बिभयानि इति। अग्रे तावत् उच्यते न चैव अस्ति विशेषः। अत्र कश्चन विशेषः नास्ति। प्रत्ययात् पूर्वम् उदात्तं कथयतु भवान्, न वा कथयतु,
कथमिति प्रत्ययाद्वा पूर्वस्य उदात्तत्वे सति आटो वा उदात्तत्वे सति आटो वा उदात्तं स्यात् प्रत्ययात् पूर्वम् उदात्तं स्यात् तत्र न कश्चन दोषः कथम् अपि च पिद्भक्ता पिद्ग्रहणेन गृह्यते यह अपित् अपि भवति परन्तु पिद्भक्तः यदा पितः सह अंगम भवति तर्हि पिद्ग्रहणेन तस्यापि ग्रहणं भवति तेन अत्र किं स्यात् आटः आगमः भवति पितः एव फलतः आट् विशिष्टस्य आनि इत्यस्य इत्यस्मात् यत् पूर्वम् अत्र भ घटकः आकारः स एव अत्र स्यात् इति अनया रीत्या इत्युक्तं वर्तते। इदं तर्हि प्रयोजनं प्रत्यात् पूर्वस्य उदात्तं यथा स्यात् आटः एव मा भूत् आटः एव मा भूत् प्रत्यात् पूर्वं यत्तद् उदात्तं स्यात् एतदर्थम् अत्र प्रत्ययग्रहणं कृतं वर्तते। तदा भाष्यकारः एतस्मिन् विषयेपि विचारयति सः कथयति एतदपि एतस्य प्रयोजनं न विद्यते एतदपि नास्ति प्रयोजनं कथं पिद्भक्ता पिद्ग्रहणेन ग्राहिष्यते पिद्भक्ता पिद्ग्रहणेन अर्थात् यदागमाः तद्गुणीभूता तद्ग्रहणे गृह्यन्ते इति कृत्वा आटः अपि तत्र पिद्ग्रहणेन ग्रहणं स्यात् अतएव अत्र उक्तं पिद्भक्ता पिद्ग्रहणेन ग्राहिष्यते तर्हि एवं तर्हि सिद्ध्यति यत् प्रत्ययग्रहणं करोति तद् ज्ञाप्यते आचारः स्वरविधौ संघातः कारी भवति स्वरविधौ संघातः संघातः नाम समुदायः सम्पूर्णः अत्र आगमविशिष्टः स समुदायः अत्र कारी भवति किमेतस्य ज्ञापने प्रयोजनं चित् स्वरात् तस्यादिभ्योऽनुदात्तत्वं प्रतिषेधेन इति यदुक्तं तदुत्पन्नं भवति किं तात्पर्यम् यदा अत्र इतः पूर्वं सूत्रम् आगतम् आसीत् यस्य व्याख्यानम् अत्र जातं वर्तते पूर्वमेव तास्यानुदात्तेन गिन्दुपदेशात् लसार्धातुक मनुदात्तमन्यङ्गोः एतत् सूत्रं यद् वर्तते तत् चित्स्वरात् तास्यादिभ्यो अनुदात्तत्वं विप्रतिषेधेन इति समाहितं तत्र अर्थात चित् स्वरात् तस्यादिभ्याति सूत्रेण यत् अनुदात्तं भवति तद् विप्रतिषेधेन भवति यो हि चित् स्वरस्य अवकाशः युच प्रत्यान्तः चलनः चोपनः इत्यं भूतानि उदाहरणानि सन्ति तासादिभ्यो तनुदात्तस्य आस्ते शेते इति वर्तेते आसीनः शयानः यत्र आसीनः शयानः इत्यत्र एतेषु स्थलेषु अत्र तत्र स्थलं वर्तते शानच् प्रत्ययः अत्रापि प्राप्नुयात् उभयोः प्राप्तिः भवति तो तासादिभ्यः इति अनुदात्तं विप्रतिषेधेन भवति अत्रापि तथैव विप्रतिषेधेन अनुदात्तता तत्र जाते अतः तत्र दोषः न भवति इति समाहितम् इत्यर्थः अत्र कैयटग्रन्थः अपि अवलोकनीयः कैयटः अथ प्रत्ययग्रहणमिति प्रतीकमादाय भ्यादिभ्यः परः प्रत्ययः एव पित् सम्भवति इति प्रश्नः अग्रे तावत् आटः पूर्वस्य अत्र यत् कथनं वर्तते आटः पूर्वस्य मा भूत् बिभयानि इति इत्युक्तं वर्तते एतस्य व्याख्यानं कैयटः करोति आडुत्तमस्य पिच्च इति पित्तम् आटः एव विधीयते इति पक्षाश्रयणेन इदम् उक्तम् आट् च आगमः न प्रत्ययः अतः आटः प्रत्ययत्वेन ग्रहणं न भवति किन्तु अत्र पित् भवति इति कृत्वा तस्य ग्रहणम् अत्र कर्तुं शक्यते इति रीत्या अत्र प्रश्नः प्रत्यय इत्युक्ते विभयानि इत्यत्र नि इत्यस्मात् पूर्वः यः
आटः आकारः यकारोत्तरवर्ती स उदात्तः भवति इति तत्र आशयः वर्तते। अत्र यदुक्तम् अत्र वर्तते नैचैव अस्ति विशेषः प्रत्याद् वा पूर्वस्य उदात्ते सति आटो वा इति यः भाष्यग्रन्थः तत्र उच्यते। अत्र यः प्रत्ययात् पूर्वः स एव आट् इति विशेषाभावः। तो आटः पित्वं भवति, प्रत्यात् पूर्वं पित्वं भवति, तस्य आत्वं भवति इति तत्र भिन्नं स्वरूपं तस्य नास्ति इत्यर्थः। अग्रे अपि च पिद्भक्तः पिद्ग्रहणेन ग्राहिष्यते इत्यस्य कः आशयः इत्यस्य आशयम् अत्र कथयति। पित्वं लोडुतमस्यैव विधीयते। पित्वम् आटः न विधीयते, अपि लोडुतमस्य पित्वं विधीयते, न तु आटः इति। आट् सहिता लोडुत्तमः पित् भवति, ततश्च पूर्वस्य उदात्तत्वं भवत्येव इति तात्पर्यम्। अतएव अत्र उच्यते प्रत्यात् पूर्वम् उदात्तं यथा स्यात् आटः एव मा भूत्। अत्र आटः एव मा भूत् इति विषये कथयति। लोडादेशात् पितः पूर्वम् आट् भवति, प्रत्ययात् पूर्वः न भवति स। कथम् आट् सहितस्य प्रत्ययत्वात् इति मत्वा अत्र तथा व्यवहारः जायते। अग्रे तावत् यत् एतदपि नास्ति प्रयोजनं पित्ग्रहणेन ग्राहिष्यते इति उक्तम्। अन्यत् अग्रे तावत्र एवं तर्हि सिद्धे सति यत् प्रत्ययग्रहणं करोति यद् ज्ञाप्यते आचारः सर्वविधौ संघातः कारी भवति इति। एवं तर्हि इति एवं भूतस्य भाष्यग्रन्थस्य अत्र व्याख्यानं करोति कैयटः। सः कथयति प्रत्ययग्रहणम् अन्तरेण साट्कात् पितः पूर्वस्य उदात्तत्वे सिद्धे प्रत्ययग्रहणं प्रत्ययात् पूर्वस्य अचः उदात्तत्वं यथा स्यात् संघातस्य मा भूत् इत्येतत्। अर्थात यदा प्रत्ययग्रहणम् अस्माभिः न क्रियते तर्हि अट् सहितः पित आनि इति गृह्यते, ततः पूर्वस्य अत्र उदात्तता स्यात्। अर्थात विभयानि इत्यत्र भव घटकः अकारः उदात्तः स्यात्, न तु या घटकः आकारः। अतएव अत्र प्रत्ययग्रहणं करणीयम्। यदा प्रत्ययग्रहणं क्रियते तर्हि प्रत्ययात् पूर्वस्य अचः उदात्तत्वं भवति, स च वर्तते या घटकः आकारः स उदात्तः भवति। संघातस्य अत्र न भवति एवम् अर्थमत्र कृतम्। यतो हि संघातस्य कार्यत्वे पर्यायेण उदात्तप्रसङ्गः स्यात्। कदाचित् आटः स्यात्, कदाचित् आट् विशिष्टात् पूर्वं यः अच् वर्तते तस्य स्यात्। यदि च सर्वविधौ संघातः कार्य भवति, सम्पूर्णः समुदायः प्रकृतिवृत्ते विशिष्टः चेत् तत्र भवति, तन्निवृत्त्यर्थमेव अत्र प्रत्ययग्रहणम् अत्र अर्थवत् भवति इत्युक्तं वर्तते। अत्र यत् पूर्वसूत्रस्थं यद्वार्तिकं चित्स्वरात् तस्या दिभ्योऽनुदात्तत्वं विप्रतिषेधेनवत् इत्यस्य यत् स्मरणम् एतस्मिन् सूत्रे भाष्ये कृतं वर्तते, तस्य कः आशयः? तस्य आशयम् अत्र कैयटः प्रकटयति। सः कथयति यतः लसार्धातुकस्य सर्वस्य अनुदात्तत्वं न त्वादेः। लसार्धातुकस्य सर्वस्य अनुदात्तत्वं न तु आदेः केवलम् अनुदात्तत्वं भवति। ततो विप्रतिषेधेन एतत् उत्पद्यते। एकस्मिन् विषये प्रसंगानुदात्तानुदात्तयोः एवं रूपेण तस्य व्याख्यानं कैयटेन कृतं वर्तते। तो इत्थं विचारः अत्र प्रत्ययात् इति प्रत्ययग्रहणस्य विषये आगतः। अग्रे तावत् विचारः प्रवर्तते प्रत्ययात् पूर्वम् उदात्तं, मतलब पूर्वग्रहणं किमर्थं कृतं वर्तते। तदा उच्यते तस्मिन्नित्यनिष्ठे पूर्वस्य इति पूर्वस्यैव भविष्यति। यतो हि प्रश्नः भवति पूर्वग्रहणं न स्यात् तर्हि प्रत्ययात् पूर्वम् उदात्तं स्यात् इति अर्थः कथम् आगच्छेत्। तदा उच्यते तस्मिन् दृष्टे पूर्वस्य इति।
यतोहि एतस्मिन् सूत्रे जय श्री राम अत्र पीति इति लिखितं वर्तते। तो पिति इत्यनेन पित् प्रत्ययः गृह्यते। तो प्रत्ययाव्यवहित पूर्वः यः वर्तते तस्य उदात्तता स्यात् इत्यर्थः। अत्र पिति इत्यनेन उपस्थितः यः तस्मिन् दृष्टे पूर्वस्य इति सूत्र विशेषः परिभाषा विशेषः तस्य परिभाषा सूत्र व्यवस्थया अत्र एवं विचारः अत्र प्रवर्तते। पूर्वस्य ज्ञानं स्वयमेव भविष्यति। एवं तर्हि सिद्धे से यत् पूर्वग्रहणं करोति तद् ज्ञाप्यति आचारः स्वरविधौ सप्तम्यः तदन्त सप्तम्यो भवन्ति। किं तात्पर्यम् एतस्य? स्वरविधौ सप्तम्यः तदन्त सप्तम्यः भवन्ति। अर्थात अत्र सप्तमी औपश्लेषिकी सप्तमी न भवति स्वरविधौ इति तात्पर्यम् अनेन आयाति। स्वरविधौ सप्तम्यः तदन्त सप्तम्यः भवन्ति। यदा तदन्त सप्तम्यः भवन्ति तर्हि अत्र तस्य तादृश पित प्रत्ययान्तस्य ग्रहणम् अत्र स्यात्। तो स्वरविधौ सप्तम्यः तदन्त सप्तम्यः भवति। किमेतस्य ज्ञापने प्रयोजनम्? उपोत्तमं रीति रीति इति हृदन्तस्य ग्रहणं भवति। एवमेव पिति इति पिदन्तस्य ग्रहणम् अत्र स्यात्। गीति इति गिदन्तस्य ग्रहणं स्यात्। यथा अत्र चङन्यन्तरस्यां चङन्यन्तरस्याम् इति चङ् इत्यस्य चङन्तस्य इति ग्रहणं भवति। तदा उच्यते एवं चेत् ज्ञायते यद्यद् ज्ञाप्यते चतुरः शश इति शसन्तस्य अपि ग्रहणं भवेत्। भवान् शश इति कथयति। अत्र यथा उपोत्तमं रीति इत्यत्र हृदन्तस्य ग्रहणं भवति। यथा स्वरविधौ सप्तम्यः तदन्त सप्तम्यः भवन्ति इति इत्युक्ते अत्र स्वररूपेण इति विषये अत्र आदाय तत्र पिदन्तस्य इति पिति इत्येतत् पिदन्तस्य तत्र स्वरूपं स्यात्। यथा अत्र उक्तम् उपोत्तमरीति इति हृदन्तस्य चङन्यतरस्य इति चगन्तस्य चतुरः शश इत्यत्र शशन्तस्य इत्यत्रापि तस्य अर्थः स्यात्। तदा उच्यते अत्र तथा न भवितुमर्हति। कथमिति? शस्ग्रहण सामर्थ्यात् न भविष्यति। शस्ग्रहण सामर्थ्यात् न भवति। इतरथा हि तत्रैव अयं ब्रूयात्। अर्थात भिन्न रूपेण तस्य व्याख्यानं तत्र क्रियते। ऊठ इदं पदाद्यपुं पदाद्यपुम्रैद्युभ्यः चतुर्भ्यश्च इत्येतस्मिन् विषये अत्र विचारितम्। ऊढिदं पदापुम्रैद्युभ्यः चतुर्भ्यश्च अत्र एवं स्वरूपं तस्य भवति सूत्रस्य। अत्र प्रतीप ग्रंथे किंचित वयं विचारयामः। पूर्वग्रहणम् अर्थात प्रत्यये पिति इति पूर्वग्रहण विषये अत्र चिन्तनं भवति। संघातस्य प्रत्ययान्तस्य कार्यनिवृत्त्यर्थं पूर्वग्रहणं स्वरविधौ तदन्तस्य कार्यत्वं ज्ञापयति। यदुक्तम् आसीत् पूर्वं विभुसिद्धे सति यत् पूर्वग्रहणं करोति तद् ज्ञाप्यति आचार्यः स्वरविधौ सप्तम्यः तदन्त सप्तम्यः भवन्ति इति विषये अत्र कैयटः कथयति। संघातस्य प्रत्ययान्तस्य कार्यनिवृत्त्यर्थं पूर्वग्रहणम् अत्र स्वरविधौ तदन्तस्य कार्यत्वं ज्ञापयति। तदन्त पक्षे च अयम् अर्थः भ्वादि विहित पिदन्तस्य उदात्तत्वं भवति इति तात्पर्यं जायते। उपोत्तमं रीति इत्यस्य किं तात्पर्यम्? अत्र हि रीति प्रत्यये परतः उपोत्तमोदात्त प्रसंगः। रीति इति रीत प्रत्यये परे अत्र उपोत्तम प्रसंगः। प्रत्यये परतः यः उपोत्तमः। उपोत्तमः नाम प्रत्यय उत्तम इति शब्दस्य अर्थः भवति अन्तः।
उपोत्तम इत्युक्ते अन्त्य समीपवर्ती स्वरः स उपोत्तमः कथ्यते स उदात्तः भवति। ऋत् प्रत्ययान्तस्य च उपोत्तमत्वम् इष्यते। ऋत् प्रत्ययान्तः यः वर्तते स उपोत्तमः एव वर्तते। ऋत् प्रत्ययान्तस्य उपोत्तमत्वम् इष्यते। असर्वनाम स्थान ग्रहणानुवृत्त्या षट्त्रिचतुर्भ्यो हलादिः इति हलादेश्चोदात्तत्व विधानात् शशैव भविष्यति इति इत्यपि चतुर्भ्यस्य इत्यत्र कैयटः कथयति। अर्थात अश्रवनाम स्थान ग्रहणानुवृत्त्या षट् शब्दात् त्रिचतुर शब्दाभ्यां च यः हलादिः वर्तते सः अत्र किं भवति सः उदात्तः भवति एवं शशः एव तत्र भविष्यति अत्र न दोषः। एवं रूपेण पूर्वग्रहण विषय विचारः सञ्जातः। अधुना अत्र पीतग्रहण विषय पीति इत्युक्तं वर्तते यत् सूत्रे प्रत्ययात् पूर्वं पीति इति पित्ग्रहणस्य किमर्थं तदा उच्यते इह मा भूत् जाग्रति अत्र पित् नास्ति अत्र अपित् अस्ति भवति झि इति अन्ति आदेशः जायते। एवमेव अग्रे उच्यते नैतदस्ति प्रयोजनम् एतत् प्रयोजनं न भवितुमर्हति। किमर्थं भवत्येव अत्र पूर्वेणैव सिद्ध्यति तदा उच्यते इदं तर्हि प्रयोजनं दरिद्रति अत्रापि भवितुमर्हेत् अत्रापि न स्यात्। अर्थात् उच्यते आकारेण व्यवहितत्वात् न भविष्यति अत्र आकारस्य व्यवधानं वर्तते अतः न दोषः। लोपे कृते नास्ति व्यवधानं यदा लोपः भवति तदा व्यवधानं नहीं जायते। स्थानिवद् भावात् व्यवधानं तदा उच्यते स्थानिवद् व्यवधानं स्यात्। उच्यते प्रतिषिध्यते अत्र स्थानिवद् भावात् अत्र स्थानिवद् प्रतिषिध्यते। कथं प्रतिषिध्यते स्वर विधिं प्रति न स्थानिवद् भवति स्वर विधि प्रति स्थानिवद् भावः न भवति। एवं रीत्या एतस्य सूत्रस्य व्याख्यानं जायते। अग्रे तावत् सूत्रं भवति अचः कर्तृयकि। अचः कर्तृयकि यत् सूत्रं वर्तते तद्विषये काशिकाकारः कथयति यत् अत्र पूर्वम् एवं ज्ञातव्यं वर्तते यत् अचः कर्तृयकि इति सूत्रे अत्र उपदेश इति पदस्य अनुवृत्तिर्भवति। उपदेश इति पदं पूर्वसूत्रेषु कस्मिन् सूत्रे आगतम् इति ज्ञातव्यं भवति। यतोहि अत्र उपदेश इत्यस्य अनुवृत्तिः अत्र जायते। तो इतः पूर्वं सूत्रं वर्तते अदुपदेशात्। तो अदुपदेशात् इति सूत्रात् तत्र उपदेशे इत्यस्य अनुवृत्तिर् जायते इति विचारः भवति। तेन एतस्य सूत्रस्य अर्थात् प्रतिपद्यते अजन्ता ये उपदेशे धातवः तेषां कर्तृयकि अन्यतरस्याम् आदिः उदात्तः भवति इति सूत्रार्थः सम्पद्यते। यथा अत्र लूयते केदारः स्वयमेव देवदत्तः केदारं लुनाति। देवदत्तः किं केदारं लुनाति केदारस्तु स्वयमेव लूयते इति विग्रहे कर्म कर्तृप्रक्रियायाम् अत्र लूय धातोः अत्र कर्तृकर्मवत् भावे सति अत्र लट् अग्रे तावत् अत्रैव कर्तृयकि कृते तस्मिन् परे अत्र अजन्तः धातुः भवति लू इति सः उदात्तः भवति। तेन लूयते केदारः स्वयमेव स्थिर एवं स्त्री धातु स्तीर्यते स्तीर्यति तस्य रूपं स्तीर्यते स्थिर्यते सोऽपि धातुः अत्र गृह्यते।
अत्र सर्वत्र कर्तृ यखि परे अत्र लू धातुः एवं स्त्री धातुः एतत् सब तत्र उदात्तौ उदात्ताः भवन्ति सर्वे धातवः। इत्थम् अग्रे तावत् तत्र काशिकाकारः वदति यदा द्युदात्तत्वं न भवति तदा ला सार्वधातुको निघाते कृते अदुपदेश भक्त यकः एव स्वरः भवति। यदा अनेन सूत्रेण उदात्तता नैव जायते अधिदात्तता न भवति चेत् तदा पूर्वसूत्रं तास्यन दाते इत्यादि सूत्रं वर्तते तेन सूत्रेण अत्र ला सार्वधातुकः अत्र निघातः भवति। तेन अदुपदेश भक्तः यक एव स्वरः अत्र भवति। एवं उक्तम्। अग्रे तावत् उच्यते जनादीनाम् उपदेशे एव आत्मं द्रष्टव्यम्। जनादीनां विषये उपदेशे एव आत्मं भवति तत्रापि अयं स्वरः इष्यते अर्थात् अत्र जन धातु यदा अत्र आत्मं ज भवति जन आदि धातवः जन धातु अत्र ये विभाषा इति सूत्रेण अत्र आत्मं भवति तेन जायते जन्यते रूपत्वयं तत्र सिद्ध्यते स्वयमेव एवं सायते सन्यते खायते खन्यते इति रूपं जायते। अत्र एवं एतस्य व्याख्यानं वर्तते। त्रैव तत्र अचः इति किम् अचः कर्तृ अचः इति किमर्थं कृतं तस्य विषये अत्र कथितं यत् भिद्यते स्वयमेव अत्र यः धातुः सः अजन्तः नास्ति हलन्तः धातुः वर्तते अत्र न भवति। एवं कर्तृग्रहण विषये लूयतो केदारः देवदत्तेन अत्र देवदत्तेन इति कर्तृपदस्य उल्लेखः वर्तते इति धिया अत्र किं क्रियते अत्र भिद्यते इति न स्यात् एतदर्थम् अत्र अचः इति उक्तं लूयते केदारः देवदत्तेन अत्र न स्यात् एतदर्थं कर्तृग्रहणं कृतं। तो एवं विचारः अत्र सूत्रे काशिकग्रन्थे विहितः। पश्यामस्तावत् वयम् एतत् सूत्रस्य भाष्यग्रन्थः। भाष्यकारः एतद् विषये किं कथयति सः कथयति यकि रपर उपसंख्यानं यकि रपरे उपसंख्यानं कर्तव्यम् अर्थात् यकरे रपरे सति तत्र करणीयं यथा स्तीर्यते तर्हि त्वं भवति इत्युक्ते सति अति अत्र रपरः भवति वर्णरपः तर्हि तत्र रपरक अत्र यकि रपरे इति व्याख्यानं तेन यकि रपरः उपसंख्यानं कर स्तीर्यते स्वयमेव अत्रापि भवति। अग्रे उच्यते तस्य रपर कथनस्य आवश्यकता नास्ति कथमिति उपदेशवचनासिद्धम् उपदेशे यः अजन्तः स्यात् तस्य ग्रहणं भवति। पुनः भवति उपदेशवचने जनादीनां स्वरो न सिद्ध्यति जायते स्वयमेव अत्र न भवितुमर्हति। तदा उच्यते योग विभागः सिद्धः अत्र योग विभागः करिष्यते। कथं योग विभागः करिष्यते अत्र योग विभागः एवं स्यात् अजन्तानां कर्तृयकि वादि रुदात्व भवति अजन्तानां अत्र कर्तृयकि एवं अत्र भवति तेन आदि उदात्तः भवति चीयते स्वयमेव जायते स्वयमेव अत्रापि जायते योग विभागात्। ततः उपदेशे इति उच्यते उपदेशे जन्तानां कर्तृयकि वा आदि उदात्तः भवति तेन अत्र अजन्तत्वं वर्तते धातुषु। तो एवं प्रथमः योगः भवति अजन्तानां कर्तृयकि द्वितीयः योगः भवति उपदेशे उपदेशे च अजन्तानां कर्तृयकि वा आदि उदात्तः भवति इत्यर्थः निष्पद्यते। तेन स्तीर्यते स्वयमेव अत्र उभयत्र सिद्ध्यते।
तर्हि उपदेश ग्रहणं कर्तव्यम् अथवा न कर्तव्यम् इत्यपि कथनं वर्तते। कथं न हि अंतरेण उपदेश ग्रहणं योगांगम जायते। याद उपदेश ग्रहणं के तत्र तावत् तस्य योगांगता न स्यात्। अतएव अत्र उच्यते उपदेशे अजन्तानां कर्तृय की आदि उदात्ता भवति स्थिरते सन स्थिरते इत्येव रूपेण अत्र उच्यते। अत्र उपदेश ग्रहणं किमर्थं योगांग स्वरूप विधानार्थं नहि अंतरेण उपदेश ग्रहणं योगांगम जायते अथवा न कर्तव्यम्। उपदेश ग्रहणस्य सूत्रे अत्र आवश्यकता नास्ति। कथमिति प्रकृतम् अनुवर्तते अर्थात् एतस्मिन् प्रकरणे यत् सूत्रं यत्र उपदेशेत्युक्तं तेनैव अत्र सम्बन्धः अनुवृत्त्या भवति। पृथक्तया तस्य ग्रहणस्य आवश्यकता नास्ति। क्व प्रकृतम् उच्यते तास्यनुदात्तेन युदुपदेशा लसार्वधातुकमनुदात्तमन्भिङो अत्र यत् अदुपदेशात् इति पदं वर्तते तद् घटकात् उपदेश पदस्य तद् घटकस्य उपदेश पदस्य अत्र ग्रहणं भवति। पुनः प्रश्नः भवति ननु चोक्तम् उपदेशे जनादीनां स्वरः न सिद्ध्यति एतेषां कथं स्यात्। तदा उच्यते नैष दोषः नैवं विज्ञायते उपदेश वचने जनादीनां स्वरः न सिद्ध्यति। उपदेश वचने अर्थात उपदेश वाचकः यः जनादिः वर्तते उपदेश वचने विद्यमानः ये जनादयः तेषां स्वरः न सिद्ध्यति। कथं तर्हि जनादीनामपि आत्वे उपदेश वचनं कर्तव्यम्। तो एवं अत्र कथयति जनादीनामपि आत्वे कृते जायते इत्यादि स्थलेषु उपदेश वचनं कर्तव्यम्। तत्तर्हि उपदेश ग्रहणं कर्तव्यं वा न वा कर्तव्यं न कर्तव्यं प्रकृतम् अनुवर्तते। क्व प्रकृतं तस् अनुदात्तोपदेश बनोत्यादीनां अनुनासिक लोपो झल किंगिति इत्यत्र करणीयमस्ति। तो इत्थम् एतस्यापि सूत्रस्य व्याख्यानम् एवं रीत्या सम्पद्यते। अधुना तावत् अपरं सूत्रं वर्तते थलि च सेटि डन्तो वा इति सूत्रम्। एतस्य सूत्रस्य विषये काशिकाकारः कथयति सेटि थलि इडवा उदात्तः भवति अन्तो वा आदिर्वा अन्यतरस्य। अर्थात् सेटि थलि परे इट उदात्तः भवति अन्तो वा उदात्तः भवति आदिः वा उदात्तः भवति विकल्पे। यथा अत्र लुई छेदने धातुः वर्तते तस्मात् लिट् लकारः मध्यम पुरुषैकवचनः अत्र लू था इति भवति। अत्र इडागमः भवति लू इथा इति जायते। अत्र द्वित्वादिकार्ये कृते सति लू इथा इति भवति। लू घटकस्य उकारस्य गुणे अवादेशे लुलविथ इति जायते। अत्र लुलविथ इत्यत्र यदा सेट् थलि इति लिख्यते तदा लुलविथ इत्यत्र ल घटकः अकारः उदात्तः भवति। यदा अन्तः उदात्तः उच्यते तर्हि लुलविथ इत्यत्र थ घटकः अकारः उदात्तः भवति। यदा आदिः उदात्तः उच्यते तर्हि लुलविथ इत्यत्र लु घटकः उकारः उदात्तः भवति। अग्रे तावुच्यते यदा नैते त्रयः स्वराः अर्थात् आद्युदात्तता मध्योदात्तता अन्त्योदात्तता यदा एते त्रयः अपि स्वराः न सिद्ध्यन्ति तदा लिति इति प्रत्ययात् पूर्वम् उदात्तं भवति।
तो एवं चतुर्थः स्वरः तदा लिति प्रत्यात् पूर्वम् उदात्तं भवति तेन एते चत्वारः स्वराः पर्यायेण भवन्ति यतो हि चत्वारः एक कालावच्छेदेन भवितुमर्हन्ति अतः पर्यायेण भवन्ति यः स्वरः यत्र विधीयते तद्भिन्नाः सर्वे अनुदात्ताः भवन्ति अनुदात्तं पदमेकवर्जम् इति सूत्रेण अत्र प्रश्नः भवति सेटीति किं सेटि थलि परे इति कथम् उक्तं वर्तते तदा उच्यते ययाथ इत्यत्र ययाथ इत्यत्र अत्र सेटि थल् नास्ति अतः अत्र न प्रवर्तते लिति प्रत्ययात् पूर्वम् उदात्तम् इत्येवमेव अत्र स्वरः भवति ययाथ इत्यत्र लिट् पूर्वः उदात्तः भवति तो एवम् एतस् सूत्रस्य व्याख्यानम् अत्र काशिका ग्रन्थे एवं रीत्या वर्तते अधुना भाष्यरीत्या तस्य विषये विचारः भवति षेड् ग्रहणं किमर्थं न थलीडिन्तो वा इत्युच्यते षेड् ग्रहणमत्र किमर्थं न थलि ईडन्तो वा इत्येव सूत्रं स्यात् अथवा इडन्तो वा इत्युच्यमाने इह प्रसज्येत् पपक्थ इति किं तात्पर्यम् एतस्य वर्तते इति प्रश्नः उत्थापितः भगवता भाष्यकारेण उच्यते थलि से ईडन्तो वा इति नोच्यते केवलम् ईडन्तो वा इत्येवमेव सूत्रं क्रियते तर्हि पपक्थ इत्यत्रापि एतस्य सूत्रस्य प्रसक्तिः स्यात् तदा उच्यते न चैतदस्ति प्रसंगः प्रयोजनम् एतत् प्रयोजनं नास्ति कथम् अच इति वर्तते अत्र अचः कर्तृयक् इति सूत्रं पूर्वम् आगतं वर्तते तथा अच इत्यस्य अनुवृत्तिरत्र जायते अतः अत्र अच इत्यस्य अनुवृत्तेः सत्त्वात् एवं भूतं सर्वं तस्य न भवितुमर्हति अच इति वर्तते एवं तर्हि प्रयोजनं ययाथ इति भवति तो एवं उच्यते इदं तर्हि प्रयोजनं ययाथ इति प्रयोजनं भवति इद्ग्रहणादेव अत्र थल सेट् अत्र प्रतीयते एवं अग्रे अत्र सेट् ग्रहण विषये अत्र कैयटः कथयति इड् ग्रहणादेव थल सेट् ग्रहीष्यते इति मत्वा अत्र प्रश्नः अत्र पपक्थ इति यत् उदाहरणं दत्तं वर्तते इडन्तो वा इत्युच्यमानः यः स्यात् पपक्थ इति तद्विषये अत्र कथयति कैयटः थलि इत्यनेन थलन्तस्य ग्रहणात् तत्रापि अन्तोदात्तत्वं स्यात् पक्षे च आदिदात्तं स्यात् लित् स्वरेण मध्योदात्तं चेष्यते इड् ग्रहणं तु यदा ईडागमः क्रियते पेचित् इति तत्र उदात्तत्वार्थम् अर्थात् तत्र उदात्तता भवति किन्तु इड् ग्रहणम् इति यदा ईडागमः क्रियते पेचित् तत्र उदात्तात्वं स्यात् यथा च लुलवित् इत्यादौ चतुर्णां पर्यायेण उदात्तत्वविधाने ययिथ इत्यादौ चतुर्थाभावे पर्यायेण उदात्तत्रयं भवति एवं इड भावेपि स्वरूपस् तत्र बाधितं जायते तो एवं रीत्या एतस्य सूत्रस्य विषये व्याख्यानम् अत्र प्रवर्तितम् अग्रे तावत् सूत्रं वर्तते संज्ञायामुपमानम् इति सूत्रं वर्तते एतस्य विषयेपि अस्माभिः चिन्तनीयं संज्ञायामुपमानम् इति सूत्रं किं करोति किञ्च तात्पर्यम् एतस्य सूत्रस्य इति वयं तावत् काशिका ग्रन्थेन ज्ञास्यामः काशिकाकारः कथयति उपमान शब्दः संज्ञायाम् आद्युदात्तः भवति संज्ञा विषये उपमान शब्दः आद्युदात्तः भवति यथा चञ्चा वर्ध्रिका खरकुटी दासी चञ्चेव चञ्चा वर्ध्रिकेव वर्ध्रिका
खरकुट्येव खरकुटी दासी एव दासी एवं अत्र उपमान विषय अत्र प्रत्ययः जातः उपान शब्द एते उपमेयस्य संज्ञाः वर्तन्ते सूत्रं वर्तते तत्र इवे प्रतिकृतौ इति सूत्रेण अत्र कन् प्रत्ययः भवति लुम् मनुष्ये इति सूत्रेण तस्य लोपः जायते अतः तत्र संज्ञायाम् उपान विषयक संज्ञायां तत्र चञ्चा शब्दः वर्धिका शब्दः खरकुटी शब्दः दासी शब्दः एते समे शब्दाः वर्तन्ते अतः एतानि उदाहरणानि अत्र दत्तानि सन्ति यद्येवं किमर्थम् उच्यते प्रत्ययलक्षणे सिद्धम् आदिदातत्वम् यत्र एवं अस्ति यद्येवं किमर्थम् इति उच्यते प्रत्ययलक्षणे सिद्धम् आदिदातम् प्रत्ययलक्षणे अत्र आदिदातात् सिद्ध्यति एतदेव ज्ञाप्यते क्वचित् ईश्वरविधौ प्रत्ययलक्षणं न भवति इति तथा च पूर्वत्रोदाहृतं पूर्वोदाहरणानि वर्तन्ते संज्ञामिति किम् अग्निर्माणवकः अत्र अग्निमाणवकस्य संज्ञा नास्ति अपितु अग्निसदृशः माणवकः इति विषये अत्र अग्निशब्दः अत्र संज्ञायां नास्ति अपितु तस्य उपमान विषये वर्तते एवं उपमानमिति किं देवदत्तः अत्र तत्संज्ञास्वरूपत्वमेव वर्तते इति कृत्वा अत्र न भवेत् इत्येवं कल्पितं तेन एवं भूतम् एतत्सूत्रस्य व्याख्यानं सम्पद्यते काशिकादृष्ट्या अधुना वयं भाष्यदृष्ट्या विचारयामः पूर्वम् अयमेव प्रश्नः भवति संज्ञायाम् उपमानम् इति सूत्रस्यैव का आवश्यकता वर्तते किमर्थम् एतत् सूत्रं कृतं वर्तते किमर्थमिदमुच्यते न नित्यादिर्नित्यम् इत्येव सिद्धं स्यात् नित्यादिर्नित्यम् इति सूत्रं सिद्धं स्यात् इनिति इत्युच्यते न चात्र इनितं पश्यामः यतो नित्यादिर्नित्यं सूत्रं तत्रैव प्रवर्तते यत् यकार इति संज्ञकः नकार इति संज्ञकः प्रत्ययः तत्र भवेन्नाम तदा तस्य प्रकृतिप्रत्यान्त शब्दस्य आदिदात्तता भवति किन्तु अत्र इतनित् किमपि नास्ति तर्हि कथं स्यात् इनिति इत्युच्यते न चात्र इनितं पश्यामः अस्तु तावत् यतो हि यत्र कन् प्रत्ययः भवति चञ्चेव चञ्चा इति तत्र इवे प्रतिकृतौ इत्यनेन कन् प्रत्ययः लुम् मनुष्येत्यनेन लोपः भवति तो यं प्रत्ययं भवान् न पश्यति सः प्रत्ययः तो हि लुप्तः वर्तते लुम् मनुष्ये इति सूत्रेण प्रत्यय लोपे प्रत्ययलक्षणेन तस्य प्रत्ययस्य तत्र बुद्धिं कृत्वा इनित्यादिर्नित्यमिति सूत्रेण आदिदात्तता स्वयमेव स्यात् संज्ञा उपमान इति सूत्रेण आदिदात्तविधानस्य का आवश्यकता वर्तते प्रत्ययलक्षणेन प्रत्ययं तत्र ज्ञातुं शक्नुमः तदा उच्यते न भवितुं शक्नोति प्रत्ययलक्षणेन तस्य परिज्ञानं कथमिति न लुमताङ्गस्य इति निषेधात् न लुमता तस्मिन्निति प्रत्ययलक्षणप्रतिषेधः तदा उच्यते अंगाधिकारोक्तस्य स्वप्रतिषेधः अंगाधिकारोक्तं यत् कार्यं तन्न प्रवर्तते लुमता शब्देन लुप्ते यदंग तत्र तत् अंगकार्यं तत्र न भवति अंगकार्य विषये प्रत्ययलोपे प्रत्ययलक्षण तत्र इति सूत्रस्य अत्र लुमता सुने लुप्ते तन्निमित्तम् अंगकार्यं न स्यात् लुमता शब्देन लुप्ते तन्निमित्तम् अंगकार्यं न स्यात् न लुमताङ्गस्य सूत्रस्य अर्थः वर्तते तेन न लुमताङ्गस्य इति निषेधः अत्र न प्रवर्तेत अंगाधिकारोक्तस्य सप्रतिषेधः न लुमताङ्गस्य इति अतः उत्तरं पठति उपमानस्य आदिदात्तत्ववचनं ज्ञापकम् अनुबन्धलक्षणे स्वरे प्रत्ययलक्षणप्रतिषेधस्य इति एतस्य उत्तरं जायते अर्थात उपमानस्य आदिदात्तत्ववचनम् अतएव संज्ञाया उपमानम् इति सूत्रेण कृतं किमर्थं ज्ञापकार्थम् उपमानस्य आदिदात्तवचनं ज्ञापकार्थं क्रियते ज्ञाप्यं किमस्ति अत्र एतद् ज्ञाप्यते आचार्य अनुबन्धलक्षणे स्वरे प्रत्ययलक्षणं न भवति अत्र आदिदात्तत्वं यत् वर्तते नित्यादिर्नित्यम् इति सूत्र विषये तत्र अनुबन्धलक्षणः स्वरः सः वर्तते नितं मत्वा इतं मत्वा
तो इतनित् किम् अस्ति अनुबन्धः अस्ति अनुबन्धलक्षणे स्वरे प्रत्यये लक्षणं न प्रवर्तते प्रश्नः भवति किमेतस्य ज्ञापने प्रयोजनं तद्वत् गर्गाः वत्साः विदाः उर्वाः उष्ट्रग्रीवाः वामरज्जुः अत्र यतो हि गर्गादिभ्यो इति सूत्रेण यः प्रत्ययः एवमेव वत्साः विदाः इत्यत्रापि तथैव तत्र अय प्रत्ययः यथा विदादिभ्यो अय तत्र अय प्रत्ययः एवं तत्र यः प्रत्ययः बहुत्वविवक्षां तस्य लोपः भवति तर्हि अत्रापि प्रत्ययलक्षणम् आदाय नित्यादि नित्यमिति सूत्रेण अत्रापि आदिदातता एतेषु सात् किन्तु न भवति नित्यादिदातत्वं न भवति एतेषु अस्ति यः च अत्रयः इत्यधितः कितः अत्रयः इत्यत्र तद्धितस्य इति कितः इति अन्तो दातत्वं न भवति अग्रे तावत् उच्यते यदि अनुबन्धलक्षणः अनुबन्धलक्षणे स्वरे प्रत्ययलक्षणं न भवति इति भवान् कथयति तर्हि पथिप्रियः मथिप्रियः इत्यत्र मथिपथो सर्वनामस्थाने इत्यादितत्वं प्राप्नुयात् यतो हि बहुव्रीहि प्रकृत्याः पूर्वं यदि पूर्वपदे स्वरः आद्युदातम् अत्र प्राप्नोति किन्तु इष्यते अत्र अन्तोदातत्वं स्यात् तर्हि किमत्र करणीयम् उच्यते एवं तर्हि आचार्यः ज्ञापयति स्वरे प्रत्ययलक्षणं न भवति इत्यर्थः अनुबन्धलक्षणे स्वरे प्रत्ययलक्षणं न भवति यत्र तादृशं प्राप्तं वर्तते तत्तु भवत्येव एवमपि सर्पिरागच्छ सप्तागच्छ अत्र आमन्त्रितस्य इत्यादितत्वं प्राप्नोति यतो हि अत्र प्रत्ययस्य लोपः वर्तते स्वरकर्तव्ये अत्र करणीयं वर्तते कथं स्यात् इह च मा दातां मा हि घाताम् अत्र आदिशून्यतरस्य इति स्वरः न प्राप्नुयात् तर्हि एवं तर्हि ज्ञापयति आचार्यः सप्तमी निरिष्टे स्वरे प्रत्ययलक्षणं न भवति इति एवं रूपेण ज्ञापनं स्यात् तदा उच्यते अत्रापि दोषः एवमपि सर्वस्तोमः सर्वपृष्ठः सर्वससुप् इत्यादि तत्त्वं न प्राप्नोति तर्हि किं करणीयं तदा उच्यते एवं तर्हि अनुबन्धलक्षणे इत्येव केवल उच्यते अनुबन्धलक्षणे प्रत्ययलक्षणं न भवति अनुबन्धलक्षणे स्वरे प्रत्ययलक्षणं केवलम् एवमेव ज्ञायते तदा प्रश्नः भवति कथं पथिप्रियः मथिप्रियः एतस्य समाधानं कथं भवितुमर्हति उच्यते पथिमतो सर्वनामस्थाने लुकि लुमता लुप्ते प्रत्ययलक्षणं न भवति अर्थात् एतत्तु करणीयमेव यदि पथिमतो विषये सर्वनामस्थाने लुकि कृते अत्र एवं लुमता लुप्ते प्रत्ययलक्षणं न भवति एवं रीत्या एतस्यापि सूत्रस्य विषये एवं भूतः विचारः भगवता भाष्यकारेण विहितः अतीव शोभनः विचारः सम्यक्तया अत्र उपात्तः वर्तते अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।